नमस्ते वार्ता संस्कृतं प्रति स्वागतम् इयमत्र दुर्गा आदौ प्रमुखवार्ताः ന്യൂസ് ഹെഡ്ലൈൻസ് brought you by RG നല്ലെണ്ണ. ആർജിക്കാം നല്ലൊരു പ്രാർത്ഥനാശീലം. രമേശ് RG നല്ലെണ്ണ. अद्य डिसेम्बर् 6 दिनाङ्कः हिन्दू स्वाभिमानदिनम् अयोध्यायां श्रीरामजन्मभूमौ बाबरेण निर्मित अधिनिवेशस्मारकं धूलिसात् कृत्वा 31 वर्षाणि पूर्णतयां याति. अयोध्यायां श्रीरामक्षेत्रनिर्माणे तृप्ताः सन्ति सहस्रशः करसेवकाः. भारतस्य संसत्सभायाम् आक्रमणं करिष्यति इति उद्घोषणतया खालिस्तान् आतङ्कवादी गुर्बन्त्वन्त् सिंह पन्नो डिसेम्बर् 23 दिनाङ्कपूर्वम् आक्रमणं करिष्यति इति उद्घोषणता ख्यापिता. देहली बाबरे खालिस्तान् इति लेखनेन दृश्यानाम् उपारोपणं प्रवृत्तम्. प्रतिपक्षस्य विभजन राष्ट्रीयोपरि रूक्षविमर्शनेन प्रधानमन्त्री नरेन्द्रमोदी. भारतम् उत्तरं दक्षिणम् इति विभजयन् राष्ट्रीयकार्यसूच्यां जनाः जाग्रतां पालयति इति प्रधानमन्त्री. वार्ताः विस्तरेण. अद्य डिसेम्बर् 6 दिनाङ्कः हिन्दू स्वाभिमानदिनम् अयोध्यायां श्रीरामजन्मभूमौ मुगिला अत्याचारेण बाबरेण निर्मित अधिनिवेशस्मारकं धूलिसात् कृत्वा 31 वर्षाणि पूर्णतयां याति. मस्जिद् इति अधिकारवादम् उन्नीत सौधस्य गोपुरेषु भगवाम् आरोहितौ बलिदानिनौ कोतारी सहोदरौ संस्कृतौ संस्थास्ताद्य. षोडशशतकम्. श्रीरामजन्मभूमौ अयोध्यायां वर्तमानपुरुषोत्तमस्य बृहत् क्षेत्रं धूलिसात् कृत्वा मुगिला अधिनिवेशकारः बाबर् इस्लामिकदेवालयं निर्मितवान्. 18 शतके हिन्दू इस्लां धर्मविश्वासिनमिथः तर्ककेन्द्रम् अजायत अयोध्या. 19 शतकात् हैन्दवाः न्यायालयं परिदेवयन्तः. नियमव्यवहाराणाम् अन्तिमघट्टे भारतीयपुरावस्तुक्षेत्रं तर्कभूमौ संशोधनाय विधत्तः. भञ्जितानि विग्रहाणि क्षेत्रावशिष्टानि च परिशोधनायां प्राप्तानि सन्ति, किन्तु अनीतिः एव अवशिष्टा. 19 शतकस्य डिसेम्बर् 6 दिनाङ्के हैन्दवसङ्घटनानां नेतृत्वे स्वाभिमानिनः करसेवकाः तर्कमन्दिरं धूलिसात् कृतवन्तः. नरसिंहरावोः मुलायम सिंहस्य च सैनिकदुर्गं भञ्जयित्वा अधिनिवेशस्मारके प्रविष्टवन्तः सहस्रशाः करसेवकाः. आद्यं प्रविश्य कुम्भगोपुरे भगवान् निबद्धौ रामकुमार कोतारी शरद कोतारी भ्रातरौ बलिदानिनौ अभवताम्. नवदशोत्तरद्विसहस्रे नवम्बर् मासे 9 दिनाङ्के भारतस्य परमोन्नतनीतिपीठं 2.77 एकर्मितभूमि रामलल्ला श्रीरामजन्मभूमि तीर्थक्षेत्रं सङ्घटनायाः अधीनाय विधत्तः. अयोध्यायां निर्माणं प्रचलन् मन्दिरे प्राणप्रतिष्ठायै केवलं दिनानि अवशिष्यन्ते. आविश्वस्तरे कोडिशानां भारतीयानां गौरवं समर्थयन् राममन्दिराय आधारशिला जाता डिसेम्बर् 6 दिनाङ्कः अविस्मरणीयः भवति. वार्तादलं जनम्. प्रतिपक्षस्य विभजन राष्ट्रीयोपरि रूक्षविमर्शनेन प्रधानमन्त्री नरेन्द्रमोदी. कांग्रेस् दलाय अहम्भावः अज्ञातः च वर्तते. भारतम् उत्तरं दक्षिणम् इति विभजयन् राष्ट्रीयकार्यसूच्यां जनाः जागृतां पालयति इति प्रधानमन्त्री. पराजयतपरं कांग्रेस् राष्ट्रस्य संस्कृतिम् अधिक्षेपयति इति केन्द्रमन्त्री अनुराग ठाकुर विमर्शयत्.
पञ्चानां राज्याणां निर्वाचनफलं प्रकाशिते साहचर्ये उत्तरदक्षिणपूर्वोत्तरभारतम् इति विभजयन् कांग्रेस् प्रतिपक्षदलानां च प्रस्तावनाः रूक्षं विमर्शयति प्रधानमन्त्री नरेन्द्रमोदी। राजस्थानस्य मध्यप्रदेशस्थ छत्तीसगढ राज्याणां मतदायकान् प्रतिपक्षं परिहसति। कांग्रेस् दलाय अहम्भावः अज्ञानं च वर्तते। 70 वर्षाणां शीलानां परित्यागाय अशक्तः कांग्रेस् प्रत्याघातः अनुभूयताम् इति प्रधानमन्त्री एक्स् मध्ये अलिखत्। विभजनकारी सूचीं प्रति प्रजाः जाग्रतापालनं कुर्युः इति नरेन्द्रमोदी व्यक्तयत्। पराजयात् परं संस्कृतिं व्यक्तित्वं च अधिक्षेपति कांग्रेस् इति केन्द्रमन्त्री अनुराग ठाकुर विमर्शयत् कि कुछ लोग टुकड़े टुकड़े गैंग के साथ खड़े हैं, वो भारत के किस टुकड़े पर राज करना चाहते हैं, लेकिन हम वो हैं जो भारत के टुकड़े नहीं होने देंगे, भारत को एकजुट रखेंगे। तमिलनाडु के मुख्यमंत्री का एक बार नहीं बार बार बयान आना, डीएमके के नेताओं के सनातन धर्म, हिंदुओं और हिंदी और उत्तर भारत के खिलाफ बयान आना, ये एक सोची समझी साजिश है, सुनियोजित रणनीति का हिस्सा है, जहां भारत और भारतीयों को नीचा दिखाने का कोई कसर कांग्रेस नहीं छोड़ रही। राष्ट्रं विभजनाय प्रयत्नं कृते हि साकं वर्तते कांग्रेस्। सनातनधर्मं हैन्दवाः हिन्दी भाषा भाषमाणाः प्रति डीएमके नेतॄणां प्रस्तावः प्रत्येकगूढचिन्तनस्य अंशः वर्तते इति अनुराग ठाकुर प्रास्तौत। वार्तादलं जनम्। भारतस्य संसत्सभायाम् आक्रमणं करिष्यति उद्कुनतया खालिस्तान आतङ्कवादी गुर्बन्तु सिंह पन्नो डिसेम्बर् 23 दिनाङ्कात् पूर्वम् आक्रमणं करिष्यति इति उद्कुनताख्यापिता दृश्यसन्देशे आसीत् पन्नोः प्रत्याह्वानम्। समूहमाध्यमे उपारोपणं कृता दृश्ये गुर्बन्तु सिंह पन्नो उत्कोन्नतां करोति। निहनाय भारतं प्रयत्नम् आचरत। अस्य प्रतिक्रियायै भारतं संसत्सभाम् आक्रमणं करिष्यति इति पन्नो प्रत्याह्वानम् अकरोत्। एकोत्तरद्विसहस्रे जैशे आतङ्कवादिनः कृत संसत्सभा आक्रमणस्य 22तमं वर्षं भवति डिसेम्बर् 23। कालस्य तस्य संसत्सभा आक्रमणहेतुना वधदण्डाय विदत्तस्य अफ്സൽ गुरोः चित्रम् उपारोपणं कृत्वा भवति पन्नोः दृश्यसन्देशम्। देहली बनेगा खालिस्तान इति लेखनम् अपि अनेन प्रसारितम्। संसत्सभायाः शीतकालसम्मेलनं प्रचलन् अवसरे प्रवृत्ता पन्नोः उत्कुन्नतवादं श्रद्धेयं वर्तते। सम्मेलनं डिसेम्बर् 22 दिनाङ्कपर्यन्तं भवति। पन्नो केवलम् उत्कुन्नतां न अकरोत्, आक्रमणाय योजना प्रचलति इति रहस्यान्वेषणसंस्था सूचयन्ति। पन्नोः दृश्यप्रकाशनेन सुरक्षासंस्थाः जागृताः सन्ति। वार्तादलं जनम्। भारतीय शतकानि जालपुटानि केन्द्रगृहमन्त्रालयं निरोधयत्। नियमविरुद्ध निक्षेपेषु कर्ममण्डलेषु च वञ्चनानां कृतानि सन्ति। ऋणतिं कृतानि जालपुटानि निरोधितजालपुटानि सर्वाण्यपि विदेशनियन्त्रणाधीनानि सन्ति। केन्द्रगृहमन्त्रालयस्य वर्टिकल नेशनल साइबर क्राइम थ्रेट एनालिटिक्स यूनिट अङ्कतया इंडियन साइबर क्राइम कोऑर्डिनेशन सेंटर जालपुटानां निरोधनं करणीयमिति निर्दिशत्। नियमविरुद्ध निक्षेपेषु भागिककर्ममण्डलवञ्चनासु च अङ्गभूताः शताधिकाः जालपुटाः ऋणतीकरणाय निर्दिष्टाः अभवन्। निर्देशं संशोधितः केन्द्रगृहमन्त्रालयं शताधिकजालपुटानि निरोधनम् अकरोत्। विदेशनियन्त्रणाधीनाः सन्ति निरोधितजालपुटानि सर्वाण्यपि 2000तमवर्षस्य सूचना एवं प्रसारण नियमानुसारं केन्द्रगृहमन्त्रालयस्य प्रक्रमः प्रवृत्तः। भारते साइबर पादकानि वर्धयन् काले भारतीय साइबर क्राइम कोऑर्डिनेशन सेंटर विभिन्न जालपुटानि निरीक्षयन्ति स्म। अभिनेत्रन् कायिकक्रीडकान् च उपयुज्य एतैः प्रसारयन् विलम्बरैः अनेकाः वञ्चिताः सन्ति। जालपुटानि द्वारा विदेशसंस्थाः सामान्यजनेभ्यः कोटिरूप्यकाणि संहृतानि सन्ति। अनधिकृतप्रवचन उपयुक्तीनां महादेव बुक प्रभृतीनां जालपुटानाम् उपरि केन्द्रगृहमन्त्रालयं नियमक्रमः स्याकुर्वन्। अनेकानि जालपुटानि अधुनापि भारतीयतन्त्रांशप्रयोजकसंस्थानं निरीक्षणे वर्तन्ते। भविष्यदिनेषु अधिकानि जालपुटानि नियमक्रमविधेयानि भवितुम् अर्हन्ति। वार्तादलं जनम्। केरळराज्ये केन्द्रपद्धत्याः सर्वे अपि समयबद्धितरूपेण पूर्तीक्रियते इति मन्त्रिपरिवाराः राज्यसभायां जल जीवन मिशन द्वारा 19.91 लक्षस्य केन्द्रेषु पानजलसुविधा प्रकल्पिता। केरळे 54,000,000 एकाधिक-900 अमृत पद्धत्याः पूर्तीकृतानि सन्ति इति केन्द्रनागरिकक्षेत्रे सहमन्त्री कौशल किशोर राज्यसभायां व्यक्तयत्। 19-द्विसहस्रे वर्षे आसीत् केरले जल जीवन मिशन पद्धतिः प्रारब्धः।
प्रारम्भकाले एव 16.4 लक्षस्य गृहेषु पानजलवितरणसुविधा प्रकल्पिता। एतावत् कालं 90.91 लक्षस्य गृहेषु पानजलसुविधा प्रकल्पितेति केन्द्रसहमन्त्री प्रह्लाद सिंह पटेल राज्यसभायां JB मेहतरस्य प्रश्नाय उत्तरमदात्। त्रयोविंशत्युत्तर-2000 नवंबर 29 दिनाङ्कपर्यन्तं 37.55 लक्षस्य जलजीवन योजनाः प्रदत्ताः सन्ति। ग्रामीणमेखलायां 70.78 लक्षस्य गृहेषु नलिका योजनाम् अदात्। विद्यालयाः, अङ्गनवाडिकाः, प्राथमिकारोग्यकेन्द्राणि, स्वास्थ्यकेन्द्राणि, ग्रामपञ्चायत् सौधानि, सामूहिकस्वास्थ्यकेन्द्राणि प्रभृतिभ्यः च पद्धतिद्वारा पानजलसुविधा प्रकल्पयति। 94% ग्रामपञ्चायत्सु जलजीवन मिशन प्रयोजनम् अलभन्त। केन्द्र सर्वकारस्य अभिमान पद्धतिः अमृत द्वारा 1.154 कोटि रूप्यकाणां पद्धतिनः पूर्तीकृताः सन्ति। पानजल वितरणं, मालिन्य निर्गमन मार्गाणां निर्मितिः च अमृत पद्धतौ प्रधानतया पूर्तीकृताः सन्ति। 12,000 पद्धतिभ्यः 77,200 कोटिश रूप्यकाणि अनुमितानि सन्ति। केरले 20,900 कोटि रूप्यकाणां 11% पद्धत्यः प्रचलन्ति। पद्धतीनां प्रगतिनिरीक्षणाय अमृतद्वारिका उपयोगं करणीयमिति नगरकार्यक्षेत्रसहमन्त्री कौशल किशोर राज्यसभायां स्पष्टयत्। केन्द्रसर्वकारः केरलं विगणयतीति CPM पक्षीयानां राज्यसर्वकारस्य च आक्षेपाय उत्तरं भवति राज्यसभायां केन्द्रमन्त्रिप्रवरौ व्यक्तीकृताः गणनाः। वार्तादलं जनम्। वार्ता संस्कृतम् अत्र सम्बद्धते। अग्रिमवार्ता संस्कृतं श्वः सायं 5:15 अधिकवार्तानां दृश्यानां कृते जनTV.com सन्दर्श्यतां। शुभं भूयात्।